वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। श्रीमद्ब्रह्मसूत्रभाष्यरत्ने चतुर्थाध्यायस्य चतुर्थपादस्य चरमम् अन्तिमम् अष्टमम् अधिकरणम् अनावृत्त्यधिकरणम्। भोगमात्रसाम्यलिङ्गाच्च अनावृत्तिशब्दात् इति सूत्रद्वयात्मकम् इदम् अनावृत्त्यधिकरणं। तस्य आदौ पारायणं मुक्तस्य भोगमात्रेणैव परब्रह्मसाम्यम् अवगम्यते न तु जगत्सृष्ट्यादिव्यापारेण। कुतः तस्य साम्यस्य लिङ्गात् सोऽश्नुते सर्वान् कामान् सह ब्रह्मणा विपश्चिदा इति। अक्षरं ब्रह्म च प्रकृतिपुरुषौ च जीवेश्वरौ चेति विविधं वस्तु पश्यन्त्या चिच्छब्दवाच्यया ज्ञानशक्त्या युक्तं पुरुषोत्तमशब्दाभिधेयं परब्रह्म विपश्चित् इत्युच्यते। सह ब्रह्मणा विपश्चिता यया स्वाभाविक्या स्वरूपस्थितया सर्वान्तर्यामिणो नारायणस्य परब्रह्मणः सर्वज्ञत्वं सर्वकारणत्वम् अनादिबोधत्वं सकलचेतनाचेतनात्मकत्वं सर्वशक्तित्वम् अलुप्तदृष्टित्वं सदास्वतन्त्रत्वं नित्यतृप्तत्वं निरतिशयैश्वर्यवत्वं भक्तानुग्राहकत्वम् एकान्तिकभक्तयोग्यरसरूपमूर्तित्वं च सम्भवति। तादृग्गुणयुक्तं नारायणशब्दाभिधेयं परं ब्रह्म विपश्चित्। तेन सह तत्समानधर्मा मुक्तोऽपि सर्वान् कामान् रमणसल्लापनप्रवेशनादिमुखसुखरूपान् तद्दर्शनस्पर्शनश्रवणस्मरणकीर्तनपरिचर्यादिजन्य सुखरूपांश्च भागवती तनुसंज्ञेन अप्राकृतेन दिव्यविग्रहेणापि समश्नुते भुङ्क्ते। तथा हि स्मर्यते आत्मा रामाश्च मुनयो निर्ग्रन्था अप्युरुक्रमे कुर्वन्त्यहैतुकीं भक्तिम् इत्थं भूतगणो हरिः इति श्रुतितात्पर्यार्थः श्रीमद्भागवते। एवं श्रुतिप्रमाणं जगद्व्यापारवर्जम् इत्यधिकरणांशवचनाच्च भोगमात्रसाम्यं मुक्तस्य ब्रह्मणा सह इति निश्चीयते। अग्रे अनावृत्तिशब्दादनावृत्तिशब्दात् उक्तं परं ब्रह्मणा नारायणेन साधर्म्यं मुक्तानां भोगादिसाम्यादिह तेषां कदाचिदपि पुनरावृत्तिः यथा यज्ञादिशुभकर्मणा देवेन्द्रादिलोकारूढानां भवति तथा भवति न वा इति सन्दिह्यते। किं तावत् प्राप्तम् इति चेत् तत्राह कामान्नीकामरूप्यनुसञ्चरन् इत्यादिष्वनेकशरीरसम्बन्धोऽवगम्यते। मुक्तानां तत्सम्बन्धे सति पुनरपि शुभाशुभकर्मकर्तृत्वं प्रतीयते। पूर्वकृतस्य परब्रह्मोपासनस्य बहुकालभोगेन तत्फलक्षये सति तात्कालिककर्मसम्बन्धात् पुनरपि तुच्छसुखसंसारापत्तिः भवेत्। तथा हि
ಯಥಾ ದೇವೇಂದ್ರಾದಿಲೋಕಾರೂಢಾನಾಂ ಯಜ್ಞಾದಿಶುಭಕರ್ಮಕ್ಷಯೇ ಪುನರಾವರ್ತಿರ್ವಿಪ್ರಾದಿದೇಹಪ್ರಾಪ್ತಿಶ್ಚ ಭವತಿ ತಥಾ ವೈಕುಂಠಾದಿಪರಬ್ರಹ್ಮಪದಾರೂಢಾನಾಂ ಭೋಗ್ಯವಸ್ತುಭೋಕ್ತೃತ್ವಾದಿಸಂಬಂಧೇನ ಭೋಗಸ್ಯ ಚ ಉಪಾಸನಾರೂಪ ಪ್ರಬಲಪುಣ್ಯಕರ್ಮಕ್ಷಯಹೇತುತ್ವೇನ ಚ ತೇಷಾಂ ಪುನರಾವೃತ್ತಿರೂಪಃ ಸಂಸಾರಃ ಸಂಭವತಿ ಇತಿ ಪೂರ್ವಪಕ್ಷೇ ಪ್ರಬಲೇ ಪೂರ್ವಪಕ್ಷೇ ಪ್ರಾಪ್ತೆ ಸಿದ್ಧಾಂತಂ ವದಾಮಃ. ಸಾಕ್ಷಾತ್ಕೃತಪರಬ್ರಹ್ಮಸ್ವರೂಪಾಣಾಂ ತತ್ಪದಾರೂಢಾನಾಂ ಮುಕ್ತಾನಾಂ ಅನಾವೃತ್ತಿಃ ಸಂಸಾರೇ ಪುನರಾವೃತ್ತಿಃ ನ ಭವತಿ. ಕುತಃ ಶಬ್ದಾತ್. ಏತೇನ ಪ್ರತಿಪದ್ಯಮಾನಾ ಇಮಂ ಮಾನವಮಾವರ್ತನ್ನಾವರ್ತಂತೆ ಯದ್ಗತ್ವಾ ನ ನಿವರ್ತಂತೆ ನ ನಿವರ್ತೇತ ಯೋಗೀ ಲಿಂಗಾದ್ ವಿನಿರ್ಗಮೇ ಯದ್ಗತ್ವಾ ನ ನಿವರ್ತಂತೆ ತದ್ಧಾಮ ಪರಮಂ ಮಮ ಮಾಮುಪೇತ್ಯತು ಕೌಂತೆಯ ಪುನರ್ಜನ್ಮ ನ ವಿದ್ಯತೆ ಇದಂ ವಿಜ್ಞಾನಮುಪಾಶ್ರಿತ್ಯ ಮಮ ಸಾಧರ್ಮ್ಯಮಾಗತಾಃ ಸರ್ಗೇಪಿ ನೋಪಜಾಯಂತೆ ಪ್ರಲಯೇ ನ ವ್ಯಥಂತಿ ಚ ಇತ್ಯಾದಿ ಶ್ರುತಿ ಸ್ಮೃತಿ ವಚನ ವೃಂದಾತ್. ಅತಃ ಮುಕ್ತಾನಾಮೇಕಾಂತೋಪಾಸಕಾನಾಂ ಪರಬ್ರಹ್ಮಪದಾರೂಢಾನಾಂ ನ ಪುನರಾವೃತ್ತಿರವಗಮ್ಯತೆ ಅನಾವೃತ್ತಿಃ ಶಬ್ದಾದಿತಿ. ದಿರುಕ್ತಿಸ್ತು ಗ್ರಂಥಪರಿಸಮಾಪ್ತಿದ್ಯೋತನಾರ್ಥ. ಅಗ್ರೆ ಭಗವತಃ ಇಷ್ಟದೇವಸ್ಯ ಶ್ರೀ ಸ್ವಾಮಿನಾರಾಯಣಸ್ಯ ಪ್ರಾರ್ಥನಾ ಶ್ಲೋಕಾಃ. ಉಚ್ಚೈಃ ಪೀಠವರೆ ಮಹಾಸರಸಿ ಮದ್ಭಕ್ತವ್ರಜಾನಾಂ ಸ್ಥಿತಂ ಸರ್ವೈರ್ಮುಕ್ತಗಣೈಃ ಕೃತಾಂಜಲಿಪುಟೈಃ ಸಂಸ್ತೂಯಮಾನಂ ಮುದಾ ಬಿಭ್ರಾಣಂ ತುಳಸೀಸ್ರಜಂ ವರಕರೆ ದಕ್ಷೇ ವಲಕ್ಷಾಂಬರಂ ಮುಕ್ತಾನಂದಮುನಿರ್ನಮಾಮಿ ತಮಹಂ ಶ್ರೀ ಸ್ವಾಮಿನಾರಾಯಣಂ. ಗ್ರಂಥಾದೌ ಗ್ರಂಥಮಧ್ಯೆ ಗ್ರಂಥಾಂತೆ ಚ ಮಂಗಲಂ ಇತ್ಯೇವಂ ರೂಪೇಣ ಪೂರ್ವಜಾನಾಂ ವಚನಾನುಗುಣಂ ಮುಕ್ತಾನಂದಸ್ವಾಮಿನಃ ಸ್ವೇಷ್ಟದೇವಸ್ಯ ಭಗವತಃ ಶ್ರೀ ಸ್ವಾಮಿನಾರಾಯಣಸ್ಯ ಪ್ರಾರ್ಥನಾಪೂರ್ವಕ ಕೃತಜ್ಞತಾಭಾವಾವಿಷ್ಕರಣರೂಪ ನಮಸ್ಕಾರಾನ್ ಸಮರ್ಪಯಂತಿ. ಧ್ಯಾತ್ವಾ ಭಕ್ತ್ಯಾಂಘ್ರಿಪದ್ಮಂ ನಿಜಹೃದಿ ಲಲಿತಂ ಸ್ವಾಮಿನಾರಾಯಣಸ್ಯ ಮುಕ್ತಾನಂದೇನ ದುರ್ಗಂ ಪುರಮಧಿವಸತಾ ಭಾಷ್ಯರತ್ನಂ ಮಯೇದಂ ಸೂತ್ರಾಣಾಮುತ್ತಮಾನಾಂ ರಚಿತಮವಿತತಂ ಯರ್ಹಿ ಶಾರೀರಕಾಣಾಂ ಗೋಪಾಲಾನಂದನಾಮಾಲಿಖದತಿ ನಿಪುಣೋ ಮತ್ಕೃತೋ ಮತ್ಸಹಾಯೀ ತತ್ಪ್ರಸಾರಸಮವಾಪ್ತ ಸುಬುದ್ಧಿಃ ಸಾಧುಸೇವನ ಹರೀಕ್ಷಣಚಿತ್ತಃ ತರ್ಹಿ ಸಾಧುರಪಿ ಮಾಧವಃ ಸದಾ ಮಾಧವದಾಸಃ ತಾವುಭಾವುರುಮುದಾಧಿಸಿಷೇವೆ. ವ್ಯಾಸಾಭಿಪ್ರಾಯಬೋಧಂ ಶುಭಮಿದಮಖಿಲಿಕಂ ಅಖಿಲಂ ಶ್ರೀಹರೇಃ ಸಂಪ್ರಸಾದಾತ್ ಸಂಪೂರ್ಣಂ ಜಾತಮಿತ್ತಂ ಸುಮತಿರುಚಿಕರಂ ಭಾಷ್ಯರತ್ನಂ ಸುಬೋಧಂ ಯುಕ್ತಾಃ ಸಲ್ಲಕ್ಷ್ಮಭಿರ್ಯೇ ಭಗವದುರುಸುಖಾಃ ಭಗವದುರುಸುಖಾಶ್ಚಾಲ್ಲೇಶಮಾತ್ರಂ ಮುರಾರೇ ದೂರೇ ಸ್ಥಾತುಂ ನ ಶಕ್ತಾಃ ಪ್ರಕಟಹರಿಮುದೋ ವೀಕ್ಷ್ಯ ಸಂತು ಪ್ರಸನ್ನಾಃ. ಶ್ರೀಮನ್ಮೌಕ್ತಿಕಪುಷ್ಪಹಾರಹೃದಯಂ ಶ್ರೀವತ್ಸಲಕ್ಷ್ಮಾಂಕಿತಂ ದೇವಚ್ಛಂದಲಲಂತಿಕಾಮುಖವರಾಕಲ್ಪಂ ಲಲಾಮಂ ಸತಾಂ ತಂ ಕಾರ್ತಸ್ವರಭಾಸ್ವರಾಂಬರಧರಂ ಯಷ್ಟಿಂಕರೆ ಬಿಭ್ರತಂ ದಿವ್ಯಾಕಾರಮಹಂ ನಮಾಮಿ ಸಹಜಾನಂದಂ ಹರಿಂ ಶರ್ಮದಂ. ಶ್ರೀಮತ್ಕೌಲೇಶಾನಂದ
कौसुमहारराजिरुचिरं कर्णोल्लसत्कुण्डलं चञ्चच्चारुचलद्विचित्रवसनं प्रोत्फुल्लपद्मेक्षणं तं स्मेरास्य वितर्जितोज्ज्वलतरप्रोलेय रश्मिश्रियं वन्दे भूषणभूषणाङ्गमनिशं श्रीनीलकण्ठं हरिं निभाननस्मितसुधा सम्पृक्तबिम्बाधरं मालां श्रीहरिकृष्णमार्तिशमनं दक्षे करे बिभ्रतम् मन्दारस्थलपद्महारततिभिः सच्चन्दनैरर्चितं भक्तैः कौसुमशेखरैस्तमनिशं श्वेताम्बरं चिन्तये अम्भोजायतपत्रनेत्रयुगलं श्रेणीश्यामलकोमलाङ्गमुरुधा सद्वेदवृन्दस्थलं वृन्दस्तुतं दिव्यं दीर्घविशालभालतिलकं श्रीभक्तिधर्मात्मजं सर्वाधारमहं नमामि सहजानन्दमुनीशं मुदा श्रीशुद्धैकान्तधर्मप्रवर्तकसंसारसिन्धुनिमग्नजनवर्गनिष्कासकाधर्मतिमिरा विनाशकभास्करप्रकटपुरुषोत्तमश्रीसहजानन्दस्वाम्युपासकाग्रगण्यमुक्तानन्दमुनिविरचिते व्यासाभिप्रायबोधके द्वैपायनीयशारीरकसूत्रभाष्यरत्ने चतुर्थस्याध्यायस्य चतुर्थः पादः समाप्तश्चायं चतुर्थाध्यायः समाप्तविदं ब्रह्मसूत्रभाष्यरत्नम् तत्र अन्तिममधिकरणम् अन्तिमं सूत्रमपि अनावृत्तिशब्दादिति अनावृत्तिशब्देनैव आरब्धं भवति इति कृत्वा इदमधिकरणमपि अनावृत्त्यधिकरणम् अनावृत्तिरूपमेव फलं ब्रूते इदं शास्त्रम् इति दृढविश्वासपूर्वकम् उपपादयितुम् आरब्धमिदमधिकरणम् पूर्वकाण्डोदितं फलं निखिलमपि आवर्तिफलमेव अभिधत्ते स्वर्गादिकं फलं प्राप्यापि पुनः मानवलोकमेव आवर्तन्ते क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्यादि वचनश्रवणात् परन्तु ब्रह्मलोकम् अधिगतवता उपासकेन पुरुषेण मुक्तेन परमपुरुष अनुसन्धात्रा पुनः आवृत्तिः न शक्या कदापि पुनः न आवर्तते अध्याय समाप्ति द्योतनार्थं प्रयुक्तम् इदं सूत्रं द्विरुक्तिरूपं तथापि अनावृत्तिरूपं फलं दृढरूपेण विश्वासपूर्वकमपि उपपादयति इत्येतदपि ज्ञायते अनावृत्तिशब्दात् शब्दरूपस्य श्रुतेः परमपुरुष वाणीविलासरूपस्य प्रमाणस्य सत्त्वादेव हेतोः वाणीविलासरूपप्रमाणस्य सत्त्वादेव हेतोः तत्रापि द्विरुक्तिः दृढरूपेण तदेव प्रमाणम् एषः पुनः कथमपि नावर्तते इत्याकारक विषये अतः नित्यसुखरूपमिदं फलम्
इति दृढं प्रतिपादयितुमेव इदं चरमम् अन्तिमम् अधिकरणं भगवता श्रीव्यासेन सूत्रद्वयसूत्रणपुरःसरम् आरब्धम्। मुक्तस्य भोगमात्रेणैव परब्रह्म साम्यमवगम्यते। मुक्तस्य कृते परब्रह्म साम्यत्वं जगद्व्यापारवर्जम् इति स्पष्टरूपेण उपपाद्य जगत्सृष्टिस्थिति लय व्यापारादिषु तस्य मुक्तस्य जीवस्य कर्तृत्वं कथमपि न इति निषेधपुरस्सरम् उपपादयति। परमपुरुषस्य साम्यं मुक्तस्य कस्मिन् विषये समानता? भोगे समानता। यथा परमपुरुषः स्वीये नित्ये लोके भोगानि अश्नुते तत्रैव विद्यमानः अयं मुक्तः दासानुदासः परमपुरुषस्य किङ्करः नित्यसेवकः अपि तत्तादृशं सुखं परमपुरुष अनुगृहीतं तत् एषः अपि भुङ्क्ते। अतः भोगे एव समानता। तत्र प्रमाणं किमिति चेत् लिङ्गात् भोगमात्रे समानता इत्यस्मिन् विषये लिङ्गस्य हेतोः प्रमाणस्य सत्वात्। किं वक्ति? सोष्णुते सर्वान् कामान्। परमपुरुषस्य कामान् सर्वान् अपि एषः अपि अश्नुते। सह ब्रह्मणा विपश्चिता। विपश्चित् शब्दवाच्येन परमपुरुषेण सह युक्ते अप्रधाने ब्रह्मणा सह विद्यमानः सन् एषः जीवः अश्नुते। प्रधानरूपेण भगवान् अश्नुते। तत्प्रसादरूपेण एषः अश्नुते। यथा दिव्यमङ्गलविग्रहविशिष्टेषु मन्दिरेषु दिव्यधामसु अर्चकाः भगवद्भृत्याः सन्तः अर्चक पाचक परिचारकाः सर्वेपि भगवद्भोगादिकं भगवता सहैव विद्यमानाः सन्तः अश्नन्ति। तद्भोगान् अनुभवन्ति। आचार्यगृहेषु विद्यमानाः आचार्यमठेषु विद्यमानाः आचार्यप्रसादरूपेण तदीयान् भोगान् यथा अश्नन्ति तथा। यथा वा राजभटाः राजभृत्याः राज्ञः अन्तरङ्गभटाः राज्ञः परमपुरुषस्य भोगादिकं तत्सहैव भूत्वा राज्ञा सहैव भूत्वा अनुभवन्ति तथा इमेपि मुक्तात्मानः नित्याः सर्वेपि परमपुरुषलोके विद्यमानाः सन्तः तदीयान् भोगान् तेन सह अश्नुन्ति। सह अश्नुते मुक्तः सर्वान् कामान् ब्रह्मणा विपश्चिता सह। विपश्चिता ब्रह्मणा सह। कथं सह विपश्चित्? विविधं पश्यति इति विपश्चित्। विविधं वस्तु पश्यति। विविधं वस्तु स्वीयमेव विविधं वस्तु चिच्छब्दवाच्यं चेतनशब्दवाच्यं जीवजातं पश्यति। अचेतनशब्दवाच्यं अचिद्वस्तु जातम् अचिद्वस्तु समूहं पश्यति। तत्सर्वमपि पश्यन्नेव भुङ्क्ते। अतः सः विपश्चित्। गृहे गृहस्य यजमानाः मठे मठस्य मठाधीशाः
राजभवने राजानः मंदिरेश दिव्यमंगलविग्रह वेषेण विराजमानः भगवान् दिव्यमंगलमूर्तिः विविधं पश्यन् भुङ्क्ते। चित्रविचित्र वैविध्यरूपेण विद्यमानान् निखिलान् पश्यन्तः एव स्वीयान् भोगान् भुञ्जन्ति अश्नन्ति। एवं परमपुरुषः अपि स्वकीयान् विविधान् निखिलान् अपि चेतनान् अचेतनांश्च प्रकृतिरूपेण विद्यमानान् जीवरूपेण विद्यमानान्, अतः प्रकृतिपुरुषौ जीवेश्वरौ च विविधं वस्तु पश्यन्त्या चिच्छब्दवाच्यया ज्ञानशक्त्या युक्तं विपश्चित् विविधं पश्यति इति विपश्चित् तत् चित् चित् इति चेत् ज्ञानं ज्ञानस्वरूपं चिच्छब्दवाच्यं तत् परब्रह्मतत्त्वं पुरुषोत्तमतत्त्वं परब्रह्मतत्त्वं परमपुरुषतत्त्वम्। अतः परमपुरुषशब्दाभिधेयं तत् चिच्छब्दवाच्यं परब्रह्म तदेव परब्रह्म चित् विपश्चित् विविधदर्शनशालि ज्ञानस्वरूपं तत् ज्ञानस्वरूपरूपेण वर्तते। अतः एव विविधं पश्यति, स्वयं स्वामपि पश्यति, स्वापेक्षया भिन्नानपि निखिलान् अपि पश्यति। स्वापेक्षया भिन्नं यत् प्रकृतितत्त्वं वर्तते अनंत विचित्र स्थिर त्रसरूपेण विद्यमानं निखिलं प्रपंचं स्वरूपेणापि भिन्नं विविधं स्वभावेनापि विभिन्नं यद्वर्तते जीवतत्त्वं तदपि निखिलमपि पश्यन्नेव स्वीयान् भोगान् भुङ्क्ते। यत् युक्तं पुरुषोत्तमशब्दाभिधेयमेव विपश्चित् शब्देन उच्यते। इदं विपश्चित् परब्रह्मतत्त्वं किं करोति? स्वभावेनैव सर्वं पश्यन् सर्वं भुङ्क्ते। यथा इति स्पष्टयति, अत्र मुद्रणदोषः यया इति यथा इति स्यात्। यथा स्वाभाविक्या स्वरूपस्थित्या स्थितया सर्वान्तर्यामिणो नारायणस्य परब्रह्मणः स्वस्वरूपेणैव इदं परं ब्रह्मतत्त्वं ज्ञानस्वरूपम्। अतः एतस्य स्वरूपमेव सर्वत्र व्याप्य विद्यमानत्वं विभुरूपत्वं। विभुरूपम् इदं परब्रह्मतत्त्वं पुरुषोत्तमतत्त्वं चित्तत्वं सर्वस्यापि अन्तर्यामी अन्तः प्रविष्टः शास्ता जनानां सर्वात्मा इत्यादि श्रुति शत सिद्ध सर्वान्तर्यामी रूपेण विद्यमानमिदं परं ब्रह्मतत्त्वं सर्वान्तर्यामी नारायण शब्दवाच्यम् अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी। इदं तत्त्वं किमिति चेत् नारायण शब्दवाच्यम् नराणां सर्वेषाम् अयनम् आधारभूतम् आश्रयभूतम् नियामकरूपेण विद्यमानं परब्रह्मतत्त्वम्। अतएव इदं सर्वत्र व्याप्य विद्यमानं तत् ज्ञानस्वरूपं तत् सत् सर्वं जानाति। अतः सर्वज्ञरूपमिदम्। अतः परब्रह्मणः एतस्य नारायणस्य सर्वान्तर्यामिणः विपश्चिच्छब्दवाच्यस्य स्वभावतया एव सर्वज्ञत्वं, स्वभावतः एव सर्वकारणत्वं, स्वभावतः एव अनादिबोधत्वं। सर्वस्य कृते इदमेव कारणं भवति। सर्वत्रापि इदमेव ज्ञेयं भवति, मुख्यमिदमेव तत्त्वम्। अतः अनादिबोधत्वम् एतस्यैव
ज्ञानम् इत्यायाति चेत् एतस्यैव आदि एव नास्ति तत्तादृशं बोधत्वम् एतस्य स्वरूपम् अनादिबोधत्वं सकलेचर चेतनाचेतनात्मकं सकल चेतनाचेतनात्मकत्वं चेतनस्य अचेतनस्य च सर्वस्यापि स्वापेक्षया भिन्नस्य निखिलस्य अपि इदं चित्तत्वं विपश्चित्तत्वं स्वभावतः एव आत्मरूपेण विद्यमानम् स्वभावतः एव सर्वान्तर्यामी अतः सर्वभावतः एव सर्वस्यापि आत्मा समन्तात् व्याप्य वर्तते सर्वत्रापि सर्वस्मिन्नपि सर्वत्रापि व्याप्य वर्तते सर्वं नियमयति सर्वस्यापि कारणं भवति अनादिबोधं भवति अतः इदं तत्त्वं विपश्चित् तत्त्वं सर्वशक्तियुक्तम् सर्वशक्तिः सर्वशक्तत्वस्य विद्यशक्तित्वस्य शक्तत्वस्य विद्यमानत्वादेव हेतोः इदं विपश्चित्तत्वं चित्तत्वम् अन्तर्यामिरूपं भवति सर्वस्य नियामकं भवति सर्वत्र सर्वस्य आदिकारणं भवति एतत् सर्वं पश्यति सर्वदा पश्यति सर्वत्र पश्यति कदापि एतस्य दर्शने न लोपः एव न भवति दृष्टिरस्ति खलु एतदीया दृष्टिः तद्दृष्टिविशेषे कदापि लोपो न भवति अस्माकम् एकैकमपि चेष्टाविशेषम् अस्माभिरपि अज्ञायमानं न ज्ञायमानमपि तत् पश्यति नाम अस्माकं शरीरस्य अन्तः बहिः सर्वत्र विद्यमानं लघु लघु कंपनादिकमपि निखिलं सः परब्रह्म नारायणः पुरुषोत्तमः सार्वकालिकरूपेण पश्यति नाडीमिडितं हृदयमिडितम् इत्येवं रूपेण विद्यमान हृदय संताडनादिकं कंपनादिकमपि कदाचित् वयं नानुभवामः परन्तु सः एकैकमपि नाडीकम्पनं पूर्णरूपेण पश्यति अतः तदीय दृष्टिः अस्ति खलु तदीया दृष्टिः दर्शनं तत्र लोप एव नास्ति अतः अलुप्तदृष्टित्वं तस्य अस्माकं तु लुप्तदृष्टित्वं कदाचित् वयम् अस्मान्नेव आस्माकीनम् एतादृशं पाञ्चभौतिकदेहगतं चक्षुरिन्द्रियरूपम् इंद्रियं भगवता अनुगृहीतं वर्तते चेदपि अस्मत् पुरतः स्थूलरूपेणैव विद्यमानमपि वयं न आलोकयितुं शक्नुमः शक्ताः न भवेम कदाचित् वदामः ये एवं वा मया तु नालोकितम् इति अतः अस्माकं तु दृष्टिः लुप्तदृष्टिः अतः अस्माकं तु लुप्तदृष्टित्वं तस्य तु अन्तर्यामिणः परमपुरुषस्य परब्रह्म नारायणस्य अलुप्तदृष्टित्वम् कुतः सः विपश्चित् विविधं चिद्रूपेण भूत्वा पश्यति ज्ञानस्वरूपरूपेणैव भूत्वा पश्यति अतः अलुप्तदृष्टित्वम् एवञ्च स्वतन्त्रः अस्मत्कृते स्वातन्त्र्यं तु भगवदायत्तं कदाचित् किञ्चित् कालं भवति परमपुरुषस्य तु स्वातन्त्र्यं सार्वकालिकं स्वातन्त्र्यं सर्वदा सदा स्वतन्त्रत्वं सः पूर्णकामः नित्यं तृप्तः अस्मत्कृते तु नित्यम् अतृप्तिः
सतु परमपुरुषः नित्यतृप्तः, सर्वदा नित्यतृप्तः, सदा स्वतन्त्रः, सदा नित्यतृप्तः, सदा स्वतन्त्रत्वं, सदा नित्यतृप्तत्वं, सदा नित्यतृप्तः, सर्वाधीनः सः, सर्वमपि स्वाधीने स्थापयति, सर्वमपि तदधीनं, सर्वान्तर्यामी, सर्वव्यापकः, सर्वमपि स्वानुगुणमेव सञ्चालयति, सर्वं सर्वदा सर्वत्र पश्यति। अतः अयं सकल ऐश्वर्यवान्, निरतिशय ऐश्वर्यवत्वं, तदीयम् ऐश्वर्यम् इत्याकारकं यदस्ति तस्य ऐश्वर्यस्य कृते योऽयम् अतिशयः, सः अतिशयः इयत्तापरिमितिपूर्णा नास्ति, इयत्तापरिमितिमपि अतिरिच्य विद्यमानः अतिशयविशेषः तदीय ऐश्वर्यम्। अस्माकं समीपे विद्यमानस्य विद्यमानम् ऐश्वर्यम् अस्मत्कार्यार्थमपि कदाचित् नायाति, तदपि धनधान्यादिरूपमेव। एतदीयं तु एवं नास्ति, अहमपि तदैश्वर्यं, मदीया बुद्धिरपि तदैश्वर्यं, मदीय एकैक अवयवः अपि तदैश्वर्यं, मदीय नाडी मिडितादिकमपि कम्पनादिकमपि तदीयम् ऐश्वर्यं, सर्वं तदैश्वर्यम्। अतः ऐश्वर्यस्य इयत्ता परिमितिः, ऐश्वर्यस्य योऽयम् अतिशयः वर्तते, ऐश्वर्यस्य योऽयम् अतिशयः वर्तते, तदतिशये अपि इयत्ता परिमितिः नास्ति। अतः निर्गतः अतिशयः यस्मात् सः निरतिशयः, निरतिशय ऐश्वर्यं तदीयम्। अतः निरतिशय ऐश्वर्यवत्वं परमपुरुषस्य गुणः। एतत् सर्वमपि न केवलं तावदेव, ये परं अस्मन्मध्ये भक्ताः, भगवति भक्तियुक्ताः, भगवद्ध्यानपराः, भगवद् आनन्द आराधनपराः, ते शरणागताः भवन्ति चेत् तेषाम् अनुग्रहं करोति। अतः तदनुग्राहकत्वं तावन्निरतिशय ऐश्वर्यवत्वं वर्तते चेदपि कुत्रापि तत्कृते कदापि अहंभावः नास्ति। ये परं नताः भवन्ति, शरणागताः भवन्ति, स्वाधीनाः भवन्ति, परमपुरुषाधीनाः भवन्ति, तदाराधकाः भवन्ति, तेषाम् अनुग्रहमेव सर्वदा करोति। अतः भक्तानुग्राहकत्वमपि तदीयः गुणः। कस्य? विपश्चित्तत्वस्य, परमपुरुषस्य। एकान्तिक भक्तयोग्य रसरूपमूर्तित्वम्। एकान्तरूपेण ये भक्ताः तस्य उपासनं कुर्वन्ति, तेषां कृते परमरसपूर्णमूर्तिविशेषरूपेण भवति। नाम दिव्यमङ्गलविग्रहविशिष्टः सन् तेषां कृते सततं स्वीयं दर्शनसुखम् अनुगृह्णाति। तदपि रसरूपमूर्तित्वं। रसो वै सः रसगृह्येवायल्लब्ध्वानन्दी भवति इति रसस्वरूपेण विद्यमानं तं पूर्णरूपेण अवाप्य एते परमसुखम् अनुभवन्ति। अतः ये परं भक्ताः, एकान्तिकभक्ताः, तेषां कृते अनुभवयोग्यरूपेण रसरूपमूर्तिः अपि एषः परमपुरुषः विपश्चित्तत्वरूपेण विद्यमानः परब्रह्मनारायणः भवति। अतः स्पष्टयन्ति
यथा स्वाभाविक्या एव एतत् सर्वं तदीय स्वभावसहजरूपेण विद्यमानः गुणविशेषः अस्वाभाविकः न कल्पितः इत्येवं रूपेण न कृत्रिमरूपेण विद्यमानः न वयं कदाचित् केषाञ्चित् कृते सुखरूपेण नटनं कुर्मः कृत्रिमरूपेण भवामः परन्तु परमपुरुषः स्वभावरूपेणैव एतेषां सर्वेषां कृते रसरूपमूर्तिमान् भवति भक्तानां कृते एतत् सर्वमपि यथा स्पष्टयन्ति स्वाभाविक्या एव परब्रह्मणः एतत् सर्वमपि सम्भवति इत्यर्थः तथा एते अपि भक्ताः मुक्ताः तत्सदृशाः भवन्ति तद्गुणयुक्ताः भवन्ति नारायण शब्दाभिधेय परब्रह्मरूपाः भवन्ति नाम परब्रह्म सदृशाः भवन्ति तद्गुणगण विशिष्टाः भवन्ति नाम तत्सदृश एते स्वरूपादिकं एतेषु भवति सर्वशक्तिमत्वं भवति सकलचेतनाचेतनात्मत्वं स्वातन्त्र्यं नित्यतृप्तत्वं